रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे अभाय च दूरे अभाय च नमः अन्ते च हनीषसे च नमो वृक्षाभ्यो हरिकेन्द्राभ्यो नमस्ताराय च नमः शम्भवे च मयोभवे च नमः सिंहाय च मदक्षराय च नमः शिवाय च शिवधराय च ॐ नमः शेषाय च पूर्याय च नमः कार्याय च भाग्याय च नमः प्रकरणाय च करणाय च नमः आचार्याय च लाड्याय च नमः सत्याय च भेन्द्राय च नमः श्रीभक्ताय च प्रभात्याय च ॐ नमः इन्द्राय च प्रबन्धाय च नमः पितुंसुराय च क्षयनाय च नमः कपर्दिने च बृहस्पते च नमो गोष्ट्याय च कृत्याय च नमः कल्याय च वेद्याय च नमः काट्याय च हेष्ठाय च नमो हृदयाय च निवेद्याय च नमः पागुभव्याय च हरस्याय च नमः शुक्याय च हरिद्राय च नमो लोक्याय च लक्ष्याय च नमः सूर्याय च सूर्याय च नमः अन्याय च वर्णभद्याय च नमो बगुणमानाय च हरिद्रवे च नमः पुरवे च प्रस्थितवे च नमो भक्तिविवेभ्यो देवानामुहृदयेभ्यो नमो विक्षीणतेभ्यो नमो विजृम्भक्तेभ्यो नमः निवहतेभ्यो नमः आदिभक्तेभ्यः रात्रे अन्धवस्पदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां नाभेर्माधवो येषां किञ्चनामवतु याते रुद्रशिवाधनु शिवा विश्वाभेषति रुद्रस्य भेषति दशाधो रुद्रशिवसे मादो रुद्राय तपसे महत्तिदे क्षयद्वीराय प्रधनाय मतिं नमस्ते नमः शिवसे रुद्रपदे विश्वं पुरुषं ज्ञाने धन्यं नरासुरं पुराणो रुद्रोपमयस्य क्षयद्वीराय नमसाभिधे यच्छङ्खयाश्चमनुराधियो दिवातस्यामावरुद्रप्रणीनो ॐ मानो महान्तसमानो अभ्यगं मानवक्षरं प्रभुतमानभुक्षितो मानो वधे प्रब्रह्मोदमादरो प्रियामानः तनुवो रुद्ररीशः मानस्तु भगेतमरे मान आयुष्मानो गोष्मानो अस्तेषीशः वीरान्मानो रुद्रभामिगोवधेर्हायुष्मन्तो नमसामिधेमदे आरात्रे भोष्णमुदवो रक्थे खगद्वीराय पुण्यमस्ते दत्तु रक्षार्थो अधिकदेव सुरुजराय कर्मगच्छत्तिवरः सुरिपुरङ्गत्तभञ्जुवानं सुरन्नभीमहुपहस्रुमुद्रम् मृडादित्रे रुद्रस्तवाढो न्यन्ते अस्मन्निरबन्धुहेन परिणो रुद्रस्य भेदर्वृणक्तुमविद्वेषस्य दुर्मतिर्